पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। नमोऽस्तु रामाय सलक्ष्मणाय देवै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्गमरुद्गणेभ्यः पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् स च सर्वान् समानीय वानरर्षभः दिशः प्रस्थापयामास दिदर्क्षुर्जनकात्मजाम् ततो गृध्रस्य वचनात् सम्पातेर्हनुमान् बली शतयोजन विस्तीर्णं पुप्लुवे लावणार्णवम् तत्र लङ्गां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गताम् निवेदयित्वा विज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रीसुतानपि सुरमक्षं च निष्पृश्य ग्रहणं समुपागमत्। अस्तु महोदय, हरि ओम्, धन्यवादः। महान् सन्तोषः, उत्तमं भगिनि। अहं शेर् करोमि। अद्य वयं रघुवंशस्य द्वितीयसर्गे चितानां श्लोकानाम् अन्तिमश्लोकं प्रति वयम् आगतवन्तः। अत्र द्वितीयसर्गे एषः श्लोकः अन्तिमश्लोकः इति न, इतोपि श्लोकाः सन्ति, किन्तु वयं केवलं चितानां श्लोकानां वयं पठन्तः स्मः। अस्मिन् कोविदपाठ्यक्रमे विद्यमानश्लोकेषु अन्तिमः श्लोकः एषः श्लोकः। यावत्पर्यन्तं किं जातं? दिलीपः सुदक्षिणासः वसिष्ठस्य आश्रमम् आगतवान्। कारणं सः सन्तानप्राप्तिं कामयमानः आसीत्। अतः गुरोः आशीर्वादं प्राप्तुं केन कारणेन एतत् सर्वं न अभवत्, कीदृशपरिष्कारः करणीयः इति ज्ञातुं दिलीपः पत्न्या सह तत्र आगतवान्, वसिष्ठस्य आश्रमम् आगतवान्। वसिष्ठः तम् आदिशितवान्, तस्य आज्ञां कृतवान्। मम होमधेनुः नन्दिनी अस्ति, तस्याः सेवां करोतु इति। सः सेवां करोति स्म सुदक्षिणासः। एकस्मिन् दिने नन्दिनी एकां गुहां हिमालय पर्वते विद्यमानां गुहां सा प्रविष्टवती। तत्र एकं सिंहं नन्दिन्याः धेनोः आक्रमणं कृतवान्। तं सिंहं हन्तुं दिलीपः राजा प्रयत्नं कृतवान्, किन्तु सफलं न जातं। तस्य हस्तः स्तब्धः। मनुष्यवाचा सिंहः
दिलीपम् उक्तवान्, अहं केवलम् एकः साधारण सिंहः इति न चिन्तयतु, अहं किङ्करः, अहं शिवस्य सेवकः, शिवेन नियुक्तः, पार्वत्या च नियुक्तः, अत्र विद्यमान देवदारु वृक्षस्य रक्षकः अहम्। अस्मिन् प्राङ्गणे यः कोऽपि प्राणी आगच्छति चेत् तं मारयित्वा अहं खादामि। शिवेन तादृशम् उक्तमस्ति। अतः भवतः आयुधं मम उपरि किमपि न करोति, भवान् प्रतिगच्छतु, आश्रमं प्रति गच्छतु इति उक्तवान्। बहु वार्तालापः प्रचलति द्वयोः मध्ये, सिंहदिलीपयोः मध्ये वार्तालापः। अन्तिमे दिलीपः उक्तवान्, मम शरीरं भवान् खादतु, धेनुं त्यजतु इति। सिंहः अङ्गीकृतवान्। यदा सिंहः अङ्गीकृतवान् तदास्तु इति उक्तवान्, तत् क्षणे एव दिलीपस्य स्तब्धः हस्तः विमुक्तः जातः, फ्री जातः। सः स्वस्य आयुधानि भूमौ स्थापितवान्, अनन्तरम् अधोमुखः सन् सिंहस्य कृते स्वस्य शरीरं समर्पितवान्। सः दिलीपः सिंहस्य आक्रमणम् अपेक्षयन् अत्र अधोमुखः आसीत्, किन्तु अत्र किमपि आक्रमणं न अभवत्, पुष्पवृष्टिः जाता। अनन्तरम् एकवाक्यं श्रुतवान्, उत्तिष्ठ वत्स इति। आश्चर्यचकितः नृपः दिलीपः उत्थितवान्। अत्र दृष्टवान् केवलं धेनुः नन्दिनी आसीत्, सिंहः न आसीत्। पुनः सः विस्मितः। तस्मिन् समये धेनुः नन्दिनी उक्तवती, एतत् सर्वं माया, वास्तविकरीत्या अत्र सिंहः एव न आसीत्, मया मायया कल्पितः सिंहः, भवतः सेवायाः दृढत्वं परीक्षितुं मया कल्पितः सिंहः। अहम् इदानीं बहु सन्तुष्टः अस्मि। भवतः गुरुभक्तिः अनन्तरं मम सेवा श्लाघनीया। अहं केवलं धेनुः इति न चिन्तयतु, क्षीरं दातुमेव मम सामर्थ्यम् अस्ति इति न चिन्तयतु। अहं कामधेनुः, यथेष्टं वरं याचय, अहं दास्यामि इति सा उक्तवती। सन्तानं याचयमानः दिलीपः प्रार्थितवान्, मम सन्तानभाग्यं ददातु इति। सा अङ्गीकृतवती। अनन्तरम् उक्तवती, एक पर्णपुटे मम क्षीरस्य दोहनं करोतु, दुग्ध्वा तत् क्षीरं पिबतु इति सा प्रीत्या उक्तवती। किन्तु दिलीपः झटिति तस्याः क्षीरं दोग्ध्वा पातुं न इष्टवान्। कारणं तस्य चिन्तनम् आसीत्, धेनोः क्षीरपानस्य अधिकारः प्रथमं तस्याः वत्सस्य एव, तदनन्तरम् एषा वसिष्ठस्य होमधेनुः, अतः द्वितीय अधिकारः अत्र होमकार्यार्थं तस्याः क्षीरस्य प्राप्तिः। तदनन्तरम् अवशिष्टं क्षीरमेव पातुं मम अधिकारः इति सः चिन्तितवान्। तादृशं सः उक्तवान् अपि। एतत् सर्वम् अस्माकम् अत्र चित्रश्लोकेषु न सन्ति। सा अपि अङ्गीकृतवती। तस्याः आनन्दः अधिकः जातः। तथैव भवतु इति सा अपि अङ्गीकृतवती।
नन्दिनी अनन्तरं दिलीपः आश्रमं प्रति गतवन्तौ। आश्रमे वत्सस्य क्षीरपानम् अभवत्। अनन्तरं क्षीरं होमार्थमपि स्वीकृतं, होमकार्याणि समाप्तानि। तदनन्तरं वसिष्ठस्य अनुमतिं प्राप्तवान्। तस्य आज्ञानुसारं सः क्षीरं पिबति। अस्तु, इदानीं वयं श्लोकं पश्यामः। यत् अहम् अन्ते उक्तवान् तद् अस्मिन् श्लोके वर्णितः अस्ति। अहं श्लोकं पठामि। स नन्दिनी स्तन्यम् अनिन्दितात्मा सद्वत्सलो वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशो मूर्तमिवाति तृष्णः। पुनः अहम् एकवारं पठामि। स नन्दिनी स्तन्यमनिन्दितात्मा सद्वत्सलो वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशो मूर्तमिवाति तृष्णः। पद विभागं कुर्मः। सः नन्दिनी स्तन्यम् अनिन्दितात्मा सत्वत्सलः वत्सहुतावशेषं पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशः मूर्तम् इव अतितृष्णः। नन्दिनी स्तन्यम् एक समस्तपदम्, अनिन्दितात्मा समस्तपदम्, तद्वत्सलः समस्तपदम्, वत्सहुतावशेषं समस्तपदम्, कृताभ्यनुज्ञः समस्तपदम्, अतितृष्णः समस्तपदम्। बहु समस्तपदानि अस्मिन् श्लोके सन्ति। सन्धिं पश्यामः चेत् सः नन्दिनी, अत्र विसर्गस्य लोपः अस्ति। विसर्गसन्धि लोपः। तद्वत्सलः, सत् वत्सलः, अत्र तकारस्थाने दकारः जस्त्वसन्धि। वत्सलः वत्स, अत्र विसर्गस्य स्थाने उकारादेशः। अनन्तरम् अकार उकारयोः गुणप्राप्ति। तद्वत्सलो, अतः अत्र विसर्गसन्धि, अनन्तरम् उत्वं, तदनन्तरं गुणसन्धि। अनन्तरं वत्स हुतावशेषं, हुतावशेषम् अत्र सवर्ण दीर्घसन्धिः। कृताभ्यनुज्ञः, कृत अभ्यनुज्ञः, पुनः अत्र सवर्ण दीर्घसन्धिः। शुभ्रं यशो, अत्र अनुस्वारसन्धिः, मकारस्य अनुस्वारादेशः। यशः मूर्तं, पुनः अत्र विसर्गस्य उत्वम्, अनन्तरम् अकार उकारयोः गुण ओकारः। मूर्तम् इव अतितृष्णः। अस्तु, अत्र सामान्य अर्थं पश्यामः। सः राजा दिलीपः गुरोः वसिष्ठस्य आज्ञया वत्स हवन अविशिष्टं नन्दिन्याः दुग्धम् अत्यन्तम् उत्सुकः सन् पीतवान्। तदा द्रवरूप यशः एव पीतम् इति दिलीपस्य मनोभावः आसीत्। नन्दिन्याः स्तन्यं, स्तन्यम् इत्युक्ते क्षीरं,
स्तने भवं स्तन्यं तद्दिदम् अत्र क्षीरं सः नन्दिन्याः क्षीरम् अनिन्दितात्मा न निन्दित आत्मा आत्मा अत्र आत्मा इत्युक्ते तस्य क्यारेक्टर् इति वदामः आत्मा तस्य आत्मन् आत्मा नानार्थकः अत्र तस्य स्वभावः क्यारेक्टर् शीलम् इति अर्थे भवति अनिन्दितः सर्वश्लाघनीयगुणः तस्य निन्दनं येन केनापि न कृतं तादृश अवसरः एव तेन न दत्तः इति अर्थे अनिन्दितः सद्वत्सलः सत्सुवत्सलः अत्र सज्जनानां सः प्रियः अनन्तरम् अन्यरीत्या रिवर्स् अपि सज्जनानां मध्ये एतस्य अपि प्रीतिः अस्ति तेषामपि एतस्य उपरि प्रीतिः अस्ति तद्वत्सलः वत्सहुत अवशेषम् अवशिष्टं क्षीरं भवति नन्दिन्याः प्रथमं वत्सः नन्दिन्याः वत्सः क्षीरं पीतवान् तदनन्तरं तस्याः क्षीरं हवनकार्यार्थं यज्ञकार्यार्थं स्वीकृतं तदनन्तरं यत् अवशिष्टम् अवशेषं क्षीरं पपौ दिलीपः पीतवान् तदपि कदा वसिष्ठेन कृताभ्यनुज्ञः वसिष्ठः कुलगुरुः तस्य अनुमतिं प्राप्तवान् यदा नन्दिनी अत्र गुहायाम् उक्तवती मम क्षीरं पिबतु इति सः विनयेन उक्तवान् अत्र न एतत् सर्वम् अस्ति वयम् आश्रमं गच्छामः इति तस्य मनसि सः उक्तवान् अपि तेनोः समीपं प्रथमं भवती वसिष्ठस्य होमधेनुः अतः गुरोः अनुमतिं विना अहं क्षीरं पातुं न शक्नोमि अनन्तरं भवत्याः वत्सः अत्र अपेक्षां कुर्वन् अस्ति सः पिपासितः बुभुक्षितः अतः तस्य अधिकारः अस्ति शिरस्य उपरि भवत्याः शिरस्य उपरि यद्यपि अहं सन्तानम् इच्छामि तदर्थम् अहम् अत्र आगतवान् तथापि अहं यत्किमपि करोमि तद् क्रमेण कर्तुम् इच्छामि इति सः उक्तवान् अतः अत्र आगत्य गुरोः अनुमतिं प्राप्तवान् कृताभ्यनुज्ञः तदनन्तरं सः शुभ्रम् इत्युक्ते अत्र शुद्धं श्वेतं क्षीरं पीतवान् तद् कथम् इत्युक्ते अत्र एक दृष्टान्तं वदति कालिदासः सः क्षीरं पीतवान् तस्मिन् समये तस्य भावः साक्षात् यशः पिबति इति सः चिन्तितवान् यशः अपि कथं मूर्तं यशः अत्र द्रवरूपेण भवति वा न भवति यशः द्रवः नास्ति इट्स् नाट् ए मेटीरियल् शिवः भवतु अथवा विष्णुः भवतु विष्णुः तु सर्वव्यापी किन्तु वयं किं कुर्मः एक मूर्तिरूपेण तस्य विग्रहं कृत्वा तदेव मूर्तिरूपेण वयं भावयामः अनन्तरं तस्य मूर्तेः उपरि वयं मालां स्थापयामः अनन्तरं किमपि अलङ्कारं कुर्मः वयं भावयामः किन्तु सः विष्णुः भवतु शिवः भवतु द्रवरूपेण मेटीरियलिस्टिक् रीत्या वयं आनयितुं न शक्नुमः किन्तु तथापि वयम् आनयामः कारणम् अस्माकम् इच्छा तादृशभावः यशः एक भावः यशः एक वस्तु न सः चिन्तितवान् इदानीम् अहं केवलं क्षीरं न पिबामि अहं यशः पिबामि इति अनन्तरम् अतितृष्णः इत्युक्ते अत्र तृष्णा इत्युक्ते पिपासा थर्स्ट् किन्तु अत्र थर्स्ट् साक्षात् तादृश तृष्णा न किन्तु उत्सुकः सन्तानप्राप्त्यर्थं सः अत्र आगतवान् इदानीं तद्
कार्यं सिद्धं भवति इति कारणात् सः बहु उत्सुकः। क्षीरपानेन सन्तानप्राप्तिः भवति इति वरं दत्तवती नन्दिनी। अतः सन्तोषेण सः पपौ पीतवान्, क्षीरं पीतवान् इति अर्थः। अत्र अन्वयम् एकवारं दृष्ट्वा अनन्तरं प्रतिपदार्थं प्रति गच्छामः। सः अनिन्दितात्मा तद्वत्सलः वसिष्ठेन कृताभ्यनुज्ञः। ये सर्वं दिलीपस्य विशेषणं। दिलीपः, सः दिलीपः अनिन्दितात्मा, तादृश कैरेक्टर्। तद्वत्सलः वसिष्ठेन कृताभ्यनुज्ञः। सः वत्स उतावशेषं नन्दिनी स्तन्यं, नन्दिन्याः क्षीरं शुभ्रं मूर्तं यशः इव अतितृष्णः सन् पपौ। अत्र शुभ्रं क्षीरमपि अन्वेति, यशः अपि अन्वेति। शुभ्रं क्षीरं, शुभ्रं यशः। शुभ्रम् इत्युक्ते अत्र प्योर् इति अर्थे, वैट् इति अर्थे, शुद्धम् इति अर्थे भवति। तद् यशः अपि कीर्ति, प्योर् कीर्ति। अस्तु, प्रतिपदार्थं प्रति गच्छामः। पपौ पीतवान्। पा पिब् धातोः लिट् रूपं भूतकाले पपौ पीतवान्। अनिन्दितात्मा, अगर्हितस्वभावः, नाट् कण्डम्नबल् बिहेवियर्। अनिन्दितः, निन्दा अस्य न सञ्जाता इति अनिन्दितः, अगर्हितः। येन केनापि तस्य उपरि किमपि निन्दावाचकशब्दं न प्रयुक्तवान् इत्यर्थः। सः न येन केनापि न निन्दितः, अनिन्दितः। अतः तादृशः सः प्रभुः। सद्वत्सलः, सज्जनेषु प्रेमयुक्तः। तत्सु इत्युक्ते अत्र सज्जनेषु, वत्सलः इत्युक्ते प्रेमवान्, प्रेमः वत्सः। कृताभ्यनुज्ञः, विहित अनुमतिः। अनुज्ञा इत्युक्ते आज्ञा, सः प्राप्तवान्। विहित अनुमतिः दिलीपस्य विशेषणं, हैविंग obtained permission from गुरु वसिष्ठः। अनुज्ञा इत्युक्ते आज्ञा, अत्र अनुमति इति अर्थे भवति। अतितृष्णः, अत्यन्तं पिपासितः। पिपासा क्षीरपाने पिपासा इति न, अत्र स्वस्य इच्छायाः पूर्तिः भवति इति कारणात् सः उत्सुकः इति अर्थे। नन्दिनी स्तन्यं, नन्दिन्याः क्षीरं। स्तन्यं तद्धितपदं, स्तने भवं, स्तन्यं ब्रेस्ट मिल्क्। स्तन्यम् इत्युक्ते क्षीरं। वत्स उतावशेषं, वत्सस्य पानानन्तरं होमविधौ उपयुज्य, यज्ञकार्ये उपयुज्य, तदनन्तरं यत् अवशिष्टं तत् क्षीरं सः पपौ। कुतस्य इत्युक्ते हवनस्य, यज्ञस्य। अवशेषम्, अवशिष्टं। वत्स उतावशेषं एतद् क्षीरस्य विशेषणं। किमिव पपौ? मूर्तं, मूर्तम् इत्युक्ते अत्र मूर्तिः, मेटीरियल्, फिसिकल् फार्म्, द्रव्यरूपं। शुभ्रं, श्वेतं, शुद्धं। श्वेतम् इति अर्थे अपि शुभ्रम्, अनन्तरं शुद्धम् अर्थे अपि शुभ्रं। यशः इव, कीर्तिम् इव। शुभ्रं पदं यशः अपि अन्वेति, क्षीरमपि अन्वेति। शुभ्रं क्षीरं, शुभ्रं यशः। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु पदविषये। अत्र पुस्तके तात्पर्यं दत्तमस्ति, तद् वयं पठामः। अनन्तरं महोदय,
स्तने भवम् इति क्षीरं वदति किल तद् तदिदान्तं वा स्तने तदिदपदम् तद्धितपदम् अस्तु स्तने धन्यवादः स्तने भवम् इति स्तन्यम् स्तन्यम् अस्तु धन्यवादः उत्तमम् अन्ये किमपि सन्देहः अस्ति वा तात्पर्यम् अन्येद्युः वसिष्ठाश्रमे अग्निहोत्रविधिः समाप्तः वत्सः अपि क्षीरं पीतवान् ततो दिलीपः अवशिष्टं क्षीरं वसिष्ठस्य अनुमतिं सम्प्राप्य अपिबत् क्षीरम् अतीव स्वच्छं श्वेतः च आसीत् कीर्तिः एव शरीरं धृत्वा समागता इव भासते स्म तादृशम् अपूर्वं क्षीरम् अतीव आशापूर्वकं दिलीपः पीतवान् वयम् अन्वयरचनां कुर्मः क्रियापदं यदा अन्वयरचनां कुर्मः तदा किं करणीयम् अत्र विद्यमान क्रियापदं किम् इति द्रष्टव्यं तद् आधारीकृत्य प्रश्नान् पृष्ट्वा उत्तरं प्राप्य वयम् अन्वयरचनां कुर्मः पपौ पीतवान् कः पपौ सः पपौ कीदृशः सः अनिन्दितात्मा सः पुनः कीदृशः सद्वत्सलः सः पुनः कीदृशः कृताभ्यनुज्ञः सः केन कृताभ्यनुज्ञः वसिष्ठेन कृताभ्यनुज्ञः कीदृशः सन् पपौ अतितृष्णः सन् पपौ वसिष्ठेन कृताभ्यनुज्ञः सद्वत्सलः अनिन्दितात्मा सः अतितृष्णः सन् पपौ इदानीं किं पपौ नन्दिनी स्तन्यं पपौ कीदृशं नन्दिनी स्तन्यं पपौ वत्स उतावशेषं नन्दिनी स्तन्यं पपौ पुनः कीदृशं शुभ्रं वत्स उतावशेषं नन्दिनी स्तन्यं सः पपौ किम् इव पपौ यशः इव पपौ कीदृशं यशः मूर्तम् इव मेटीरियल् यशः इव यशः तो मेटीरियल् न अब्स्ट्राक्ट् कीर्ति किन्तु तदेव इदानीं क्षीररीत्या अत्र समागता कीर्तिः इति तादृशभावेन सः पपौ अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयं पदविश्लेषणं कुर्मः सः तद् शब्दः तकारान्तः पुल्लिङ्गः प्रथमाविभक्ति एकवचनं नन्दिनी स्तन्यं समस्तपदं नन्दिनी स्तन्य शब्दः अकारान्तः वनशब्दवत् अकारान्तः नन्दिनी स्तन्य शब्दः द्वितीया विभक्ति एकवचनं नपुंसकलिङ्गे भवति कारणं क्षीरस्य विशेषणं विशेषण विशेष्य भावः अस्ति नपुंसकलिङ्गे भवति अनिन्दितात्मा अनिन्दितात्मन् शब्दः नकारान्तः पुल्लिङ्गः प्रथमाविभक्ति एकवचनम् आत्मन् आत्मा तद्वत्सलः पुनः समस्तपदं सद्वत्सल शब्दः अकारान्तः सद्वत्सल शब्दः पुल्लिङ्गः प्रथमाविभक्ति एकवचनं कारणं सद्वत्सलः नृपस्य विशेषणं दिलीपस्य विशेषणं वत्सहुतावशेषं वत्सहुतावशेष शब्दः क्षीरस्य विशेषणम् अतः नपुंसकलिङ्गकः अकारान्तः वत्स उतावशेष शब्दः नपुंसकः
द्वितीया विभक्ति एकवचनम् पपौ पा पाने पा धातुः तदेव पिब् इति आदेशं प्राप्नोति लट् मध्ये परस्मैपदी लिट् भूतकालः प्रथमपुरुष एकवचनं वसिष्ठेन वसिष्ठशब्दः अकारान्तः वसिष्ठशब्दः पुल्लिङ्गः तृतीया विभक्ति एकवचनं कृताप्यनुज्ञः कृताप्यनुज्ञशब्दः अकारान्तः कृताप्यनुज्ञशब्दः पुल्लिङ्गः प्रथमा विभक्ति एकवचनं दिलीपः कृताप्यनुज्ञः अतः पुल्लिङ्गशब्दः दिलीपस्य विशेषणं शुभ्रं शुभ्रशब्दः शुभ्रम् अत्र क्षीरम् अन्वेति अनन्तरं यशः अन्वेति क्षीरमपि नपुंसकलिङ्गपदं यशः अपि नपुंसकलिङ्गपदम् अतः विशेषणम् इति कारणात् नपुंसकलिङ्गे भवति अकारान्त शुभ्रशब्दः नपुंसकलिङ्गः द्वितीयविभक्ति एकवचनं यशः यशस् प्रातिपदिकं सकारान्तः यशस् शब्दः नपुंसकलिङ्गः द्वितीयविभक्ति एकवचनम् अत्र यशः नपुंसकलिङ्गे इति कारणात् प्रथमा विभक्ति द्वितीया विभक्ति समानरूपं प्राप्नोति अतः अस्मिन् श्लोके तस्य स्थानं कुत्र अस्ति तद् दृष्ट्वा कर्म स्थाने अस्ति वा अथवा कर्तृस्थाने अस्ति वा इति दृष्ट्वा तदनुसृत्य एतद् प्रथमा विभक्ति वा द्वितीया विभक्ति वा इति अस्माभिः लेखनीयम् मूर्तं मूर्त शब्दः अकारान्तः मूर्त शब्दः नपुंसकलिङ्ग द्वितीया विभक्ति एकवचनम् इव अव्ययम् अतितृष्णः अतितृष्ण शब्दः अकारान्तलिङ्गः अतितृष्ण शब्दः प्रथमा विभक्ति एकवचनम् अतितृष्णः अत्र दिलीपस्य विशेषणम् अत्र पुल्लिङ्गः अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु नो चेत् अत्र विद्यमान समस्तपदानां विषये किञ्चित् पश्यामः नन्दिनी स्तन्यं नन्दिन्याः स्तन्यं नन्दिनी स्तन्यं षष्ठी तत्पुरुषः अनन्तरं तद् द्वितीया विभक्ति मध्ये अस्ति इति सूचयितुं नन्दिनी स्तन्यं कमातत् केवलं नन्दिनी स्तन्यम् इत्युक्ते तद् प्रथमा विभक्ति वा द्वितीया विभक्ति वा इति वयं न जानीमः अतः द्वितीया विभक्ति इति सूचयितुं तत्र कमा कृत्वा तत् षष्ठी तत्पुरुषः अनिन्दितात्मा न निन्दितः अनिन्दितः नैन् तत्पुरुषः अनिन्दितः आत्मा यस्य सः अनिन्दितात्मा बहुव्रीहि दिलीपस्य विशेषणं सद्वत्सलः सत्सु वत्सलः सद्वत्सलः सप्तमी तत्पुरुषः अनन्तरं वत्सहुतावशेषं वत्सः च हुतं च वत्सहुते द्वन्द्व इतरेतर द्वन्द्व द्वन्द्व इति कारणात् अन्तिमपदं हुतं नपुंसकलिङ्गे अस्ति इति कारणात् नपुंसकलिङ्गरूपं स्वीकरोति यद्यपि वत्सः पुल्लिङ्गपदं वत्सः च हुतं च वत्सहुते द्विवचनरूपं वत्सहुतयोः अवशेषः वत्सहुतावशेषः षष्ठी तत्पुरुषः वत्सहुतावशेषः कमातं तं किमर्थम् इत्युक्ते द्वितीया विभक्ति एकवचनम् इति सूचयितुं तं वत्सहुतावशेषम् अत्र एक इतरेतर द्वन्द्वः अस्ति अनन्तरं षष्ठी तत्पुरुषः अस्ति वत्सहुतावशेषम् अत्र पुस्तके न दत्तम् अस्ति कथञ्चित् त्यक्तः किन्तु तदपि समस्तपदमेव कृताभ्यनुज्ञः कृता अभ्यनुज्ञा यस्य सः कृताभ्यनुज्ञः अनिज्ञा
आज्ञा सर्वं स्त्रीलिङ्गपदम् अतः कृता कृता अभ्यनुज्ञा यस्य सः कृताभ्यनुज्ञः अत्र पुल्लिङ्गपदं जातं कारणं दिलीपस्य विशेषणं बहुव्रीहि मध्ये पदम् अत्र यम् उद्दिश्य तद् पदं विशेष्यं पुल्लिङ्गे भवति चेत् तद् बहुव्रीहि पदमपि पुल्लिङ्गरूपं स्वीकरोति विशेष्यं स्त्रीलिङ्गे भवति चेत् तदपि बहुव्रीहि पदमपि स्त्रीलिङ्गरूपं स्वीकरोति कारणं बहुव्रीहि विशेषणं भवति कस्य विशेषणम् इति द्रष्टव्यं तदनुसृत्य लिङ्गं भवति कारणं विशेषणं विशेष्यं द्वयोः मध्ये समानलिङ्गः समानवचनं सर्वं समानं भवति अनन्तरम् अतितृष्णः अतिशयिता तृष्णा यस्य सः अतितृष्णः पश्यतु तृष्णा स्त्रीलिङ्गपदं किन्तु अतितृष्णः कः अतितृष्णः दिलीपः अतः अत्र विशेषणं दिलीपस्य विशेषणम् अतः पुल्लिङ्गरूपम् अतितृष्णः बहुव्रीहि अथवा अतितृष्णा यस्य सः अतिशयिता अथवा अतितृष्णा यस्य सः अतितृष्णः बहुव्रीहि अत्र एकः अलङ्कारः अस्ति अर्थालङ्कारः उपमालङ्कारः तदपि पूर्णोपमा अत्र नन्दिनीस्तन्यम् अनन्तरं यशः द्वयोः मध्ये कविः साम्यं दर्शयति उपमेयः नन्दिनीस्तन्यम् उपमानं यशः अनन्तरम् उपमावाचकः शब्दः इव अस्ति अनन्तरं साधारणधर्मः शुभ्रत्वं वैट्नेस् प्यूरिटी शुभ्रत्वम् अत्र वृत्तम् उपजातिः उपेन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र इन्द्रवज्र मिश्रणम् अतः उपजाति अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु अत्र एकः विषयः अस्ति किञ्चित् अहं पठामि यद्यपि एषः श्लोकः अन्तिमश्लोकः तदनन्तरम् अत्र पुस्तके किञ्चित् लिखितमस्ति तदपि अहं पठामि कृपया पुस्तकम् उद्घाटयन्तु अत्र दशमपाठे अन्ते समासः अस्ति तदनन्तरम् अत्र लिखितमस्ति तद् अहं पठामि अन्ये द्युः आचार्यः वसिष्ठः व्रतसमाप्तिं कृतवन्तं राजानं तस्य पत्नीं सुदक्षिणां चापि स्वस्ति कथनपूर्वकं राजधानीं प्रति प्रेषितवान् स्वस्तिवाचकानि आशीर्वादं कृत्वा इति अर्थे पत्नी सहितः दिलीपः धेनुम् आचार्यम् अरुन्धतीं च प्रदक्षिणीकृत्य नगरं प्रति प्रस्थितः अरुन्धती वसिष्ठस्य पत्नी धर्मपत्नी अनन्तरं धेनुः अत्र नन्दिनी प्रदक्षिणीकृत्य च्वी प्रत्ययः शुद्धीकृत्य तादृशं प्रदक्षिणीकृत्य यदा प्रदक्षिणी अथवा ल्यबन्तं भवति यदा च्वी प्रत्ययम् उपयुज्य एक पदनिर्माणं भवति चेत् यद्यपि उपसर्गः नास्ति तथापि एतत् उपसर्गवत् भवति अतः ल्यप् शुद्धीकृत्य शुक्लीकृत्य प्रदक्षिणीकृत्य नगरं प्रति प्रस्थितः पत्नी सहितः प्राप्तवरः राजा राजधानीं प्राप्तवान् सर्वे जनाः सन्तुष्टाः अभवन् पुनरपि राज्यभारं स्वीकृतवान् दिलीपः किञ्चित् कालानन्तरं पत्नी सुदक्षिणा गर्भं धृतवती मुनीनाम् आशीर्वादः धेनोः वरः च सफलः अभवत् दिलीपस्य पुत्रः जातः पुत्रस्य नाम रघुः अतः रघुवंशं बहु प्रसिद्धः राजा अभवत् अतः एव अत्र कविः वर्णयति सः क्षीरं यशः इव पीतवान् इति अतः क्षीरं तदा यशस्वी पुत्रः प्राप्तः सूचना रघु इदानीं वयं रघुवंशं राघवः सर्वं वदामः रामः राघवः इति
रघु दिलीपः प्रसिद्धः तादृशः रघुः अपि अत्यन्तं प्रसिद्धः राजा आसीत् अत्र सूर्यकुले। अत्र किमपि सन्देहः अस्ति वा? दिलीपस्य पुत्र एव रघुः। अत्र काव्यस्य नाम अपि रघुवंशम्। कृताभ्यनुज्ञः कृता अभ्यनुज्ञा यस्य सः சொன்னேல்லையா किमर्थं येन सह न भवति अत्र? तेन एव वसिष्ठस्य समीपे अनुमतिं प्राप्तवान् किल? कृता अभ्यनुज्ञा येन सः न कृतवान् किल दिलीपः? दिलीपः कृतवान् वा? अनुज्ञां कृतवान् वा? एतत् दिलीपस्य विशेषणं न, किन्तु न न अत्र कस्य विशेषणं? दिलीपस्य विशेषणं कृता अभ्यनुज्ञा येन सह इत्युक्ते सः कृतवान् वा? दिलीपः न किल? अत्र ऋषिः एव कृतवान् किल? अत्र तृतीय न भवति, षष्ठी एव भवति। कृताभ्यनुज्ञा यस्य सः, तस्य कृते सः अनुज्ञा प्राप्ता इति एव अर्थः भवति। कारणं कस्य विशेषणं? दिलीपस्य विशेषणं। किन्तु आज्ञा केन कृता? आज्ञा तु वसिष्ठेन कृता। यद् वसिष्ठस्य विशेषणं नास्ति किल, अतः अत्र षष्ठी एव भवति, षष्ठीरूपमेव। अस्तु महोदय, धन्यवादः। उत्तमम्। अन्ये किमपि सन्देहः अस्ति वा? रघुवंशः अत्र अस्माकं पुस्तके यत् उत्तमं यत् दत्तमस्ति तत् सर्वं वयं पठितवन्तः। सुभाषितविषये किञ्चित् पठामः। अद्य सुभाषितस्य आरम्भं कुर्मः, समयः अस्ति। सुभाषितमध्ये एकैकं पृथक् तिष्ठति। एकैकसुभाषितं, सुभाषितमपि श्लोके भवति, एक पद्यमेव, तद् पृथक् तिष्ठति। पूर्व सुभाषितस्य ज्ञानं नास्ति, अतः अहं द्वितीयसुभाषितं कथं पठामि इति विषयः एव तत्र न भवति। एकैकसुभाषितम् इस् एन् इण्डिपेण्डेण्ट् ऐलण्ड्, अतः बहु सुलभम्। अनन्तरम् अत्र सुभाषितं बहु कठिनं न भवति। सामान्यतया पदानि, सामान्यपदानि प्रयुज्य सुभाषितकारः लिखति, अतः अधिक कष्टं न भवति। द्वितीयविषयः अत्र पुनः पदविश्लेषणम्, अनन्तरं सन्धिज्ञानम् आवश्यकं, किन्तु परीक्षा मध्ये सर्वम् अन्वयरचनां करोतु इति न पृच्छन्ति। केवलं सुभाषितकारः अस्मिन् सुभाषिते किं सूचयितुं प्रयत्नं करोति अथवा किम् उक्तवान् इति तात्पर्यज्ञानम् अपेक्षितम्। अनन्तरम् अत्र विद्यमानपदानां ज्ञानम्। अधिकतया यदा तत्र अन्वयरचनां करोतु इति वदन्ति, अनन्तरं समस्तपदानाम् एतद् विग्रहवाक्यं लिखन्तु इति वदन्ति, तादृशपद्धतिः अत्र नास्ति, अतः सुलभाय भवति। अत्र किमपि सन्देहः अस्ति वा सुभाषितविषये? सुष्ठु भाषितं सुभाषितम्। अत्र 20 सुभाषितानि सन्ति, एकैक पाठे सुभाषितद्वयम्। अतः अहं किं करोमि, अत्र संख्यापि दत्ता अस्ति 1 इति। अतः भवन्तः किं कुर्वन्तु, पुस्तकम् उद्घाट्य केवलम् अत्र श्लोकमेव अहं लिखितवान् अस्मि, अन्ये विषयान् अत्र तात्पर्यं सर्वम् अत्र पुस्तकम् आधारीकृत्य अहं पठामि। अनन्तरं यत्र किमपि व्याख्यानं करणीयं तद् अहं करोमि। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः, परं परोपकारार्थं यो जीवति स जीवति। अत्र सन्धिविच्छेदः करणीयः। आत्मार्थं जीवलोके अस्मिन् कः न
जीवति मानवः परं परोपकारार्थं यः जीवति सः जीवति। आत्मार्थं स्वस्य निमित्तं जीवलोके अस्मिन् लोके प्रपञ्चे कः न जीवति इत्युक्ते सर्वे जीवन्ति। मानवाः इत्युक्ते मनुष्याः, मानवाः सर्वे जीवन्ति स्वस्य सुखार्थं स्वस्य जीवनार्थं, परोपकारार्थम् अन्येषां कृते सहायं कर्तुं परोपकारार्थं यः जीवति सः एव वास्तविकरीत्या जीवति। अन्ये जनाः भूमिभाराः इति कविः अत्र न उक्तवान्, तादृशभावः सः अत्र आनयति। एकवारम् अहम् अन्वयं पठामि। अस्मिन् जीवलोके आत्मार्थं कः मानवः न जीवति, अर्थात् सर्वे जीवन्ति। परं यः परोपकारार्थं जीवति सः जीवति, सः एव वास्तविकरीत्या जीवति इति कविः वदति। अत्र परम् इत्युक्ते किन्तु, किन्तु जीवन्ति, स्वार्थं जीवन्ति, किन्तु परोपकारार्थं कति जनाः जीवन्ति, ये जीवन्ति ते एव वास्तविकरीत्या जीवन्ति। अन्ये सर्वे यद्यपि खादन्ति श्वासं कुर्वन्ति तथापि ते न जीवन्ति एव, अत्र कालयापनं कुर्वन्ति इति कविः वदति। अत्र तात्पर्यं पुस्तके अस्ति, अहं पठामि। प्रपञ्चे विद्यमानाः सर्वे अपि मनुष्याः स्वहितं स्वसुखं च सम्पादयन्ति। अतः आत्मनः निमित्तं सर्वः अपि जनः जीवति एव। परन्तु ये जनाः अन्येषां हितं अन्येषां सुखं च कामयमानाः तदर्थं जीवन्ति, येषां जीवनमेव सार्थकं जीवनम्, अन्येषां जीवनं व्यर्थजीवनम्। एतेषां जीवनं धन्यं जीवनं, तेषां ये परोपकारार्थं जीवन्ति तेषां जीवनं धन्यं जीवनं। परोपकाररहितं जीवनं तु निरर्थकमेव इति अत्र पुस्तके दत्तमस्ति। अत्र किमपि पदं न अवगच्छामि अथवा तात्पर्यं न अवगच्छामि इति अस्ति चेत् कृपया पृच्छतु, नो चेत् वयं द्वितीयसुभाषितं स्वीकुर्मः। अत्र किमपि सन्देहः अस्ति वा? अस्तु, अग्रे गच्छामः वा? पिबन्ति नद्यः स्वयमेव नाम्भः, स्वयं न खादन्ति फलानि वृक्षाः, नादन्ति सस्यं खलु वारिवाहाः, परोपकाराय सतां विभूतयः। पुनः अहं पठामि। पिबन्ति नद्यः स्वयमेव नाम्भः, स्वयं न खादन्ति फलानि वृक्षाः, नादन्ति सस्यं खलु वारिवाहाः, परोपकाराय सतां विभूतयः। सन्धि विच्छेदं कुर्मः चेत् पिबन्ति नद्यः स्वयं एव न अम्बः, स्वयं न खादन्ति फलानि वृक्षाः, न अदन्ति सस्यं खलु वारिवाहाः, परोपकाराय सतां विभूतयः। अत्र वारिवाहः इत्युक्ते मेघः, वारि इत्युक्ते जलं, जलं वहति इति मेघः। पिबन्ति, पिबन्ति बहु परिचितपदं। नद्यः स्वयमेव न अम्बः, अम्बः इत्युक्ते जलम्, अम्बस् सकारान्तपदं। जलं स्वयं न पिबन्ति नद्यः,
नदी मध्ये तु जलप्रवाहः भवति, किन्तु स्वयं नदी जलं पिबति वा न इति वदति अत्र सुभाषितकारः। स्वयं न खादन्ति फलानि वृक्षाः। वृक्षेषु फलानि भवन्ति, किन्तु वृक्षः तानि फलानि न खादति। अन्य मनुष्यः खादन्ति, अन्यजनः खादन्ति, स्वयं न खादति। अनन्तरं वारिवाहाः न अदन्ति सस्यं खलु। अदन्ति अत्ति, अद् धातु द्वितीयगणे अस्ति, अत्ति खादति इति अर्थे। वारिवाहाः मेघाः सस्यम्, अत्र वर्धमानं सस्यं प्लांट, अनन्तरं ग्रेन्स् सर्वं सस्यं न खादन्ति। तादृशमेव सतां सज्जनानां साधूनां विभूतयः। विभूतिः इत्युक्ते वेल्त्। विभूतिः धनं भवतु, सम्पत् भवतु, सर्वं तदेव विभूति। सतां सज्जनानां धनं परोपकाराय भवति। ते स्वयं तस्य उपयोगं न कुर्वन्ति। यथा नदी स्वस्य जलं न पिबति, यथा वृक्षः स्वस्य फलानि न खादति, यदा मेघः, यद्यपि मेघवृष्टिकारणात् सस्यानि उत्पन्नानि भवन्ति, तदापि मेघः एतत् सर्वं मम कारणात् अत्र उत्पन्नः, अतः अहं खादामि इति न करोति। तादृशमेव सज्जनाः स्वस्य धनं स्वार्थे उपयोगं न कुर्वन्ति, परोपकाराय उपयोगं कुर्वन्ति इति अत्र सुभाषितकारः वदति। अत्र पुस्तके अन्वयः दत्तः, अहं पठामि। नद्यः स्वयमेव अम्बः न पिबन्ति। अम्बः इत्युक्ते जलं। वृक्षाः स्वयं फलानि न खादन्ति। वारिवाहाः सस्यं स्वयं न अदन्ति खलु। सतां विभूतयः परोपकाराय भवन्ति। तात्पर्यं नदीषु जलं भवति, परन्तु नद्यः स्वयमेव तज्जलं कदापि न पिबन्ति। वृक्षेषु फलानि भवन्ति, ते वृक्षाः अपि स्वयमेव तानि फलानि कदापि न खादन्ति। जलवर्षणेन सस्यानि यथा सम्यक् प्रवृद्धानि भवेयुः तथा कुर्वन्ति मेघाः, परन्तु ते स्वेन वर्धितानि सस्यानि स्वयमेव न खादन्ति। एवमेव सज्जनाः स्वसमीपे विद्यमानानां सम्पत्तीनाम् उपयोगं स्वयं न कुर्वन्ति, अपितु परोपकारार्थमेव तासां विनियोगं कुर्वन्ति। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अग्रिमसुभाषितं प्रति गच्छामः। यदच्चेतनोऽपि पादैः स्पृष्टः प्रज्वलति सवितुरिनकान्तः तत् तेजस्वी पुरुषः परकृत निकृतिं कथं सहे। यत् अचेतनः अपि पादैः स्पृष्टः प्रज्वलति सवितुः इनकान्तः तत् तेजस्वी पुरुषः परकृत निकृतिं कथं सहे इति पदविच्छेदः। अचेतनः, अत्र चेतः नास्ति, बुद्धिः, कान्शियस्नेस्,
अचेतनः शिला भवति, तस्य चेतः नास्ति, अचेतः, किन्तु मनुष्यः चित्तसहितम् अस्ति। अनन्तरं पादैः, अत्र पादः इत्युक्ते पादः येन द्वारा वयं गच्छामः, पादाभ्यां वयं गच्छामः, किन्तु अत्र पादः इत्युक्ते किरणः, किरणः। सवितुः, सविता, सविता इत्युक्ते सूर्यः, ऋकारान्त सवितृ प्रातिपदिकं, सविता इत्युक्ते सूर्यः। अत्र सवितुः षष्ठी एकवचनम्। इन, इन इत्युक्ते अपि सूर्यः, इन अपि सूर्यः, इनः सूर्यः। इनकान्तः इत्युक्ते सूर्यकान्ति, सूर्यकान्तं मणि, कल्, सूर्यकान्तकल्। तेजस्वी, तेजः अस्य अस्ति इति तेजस्वी। अत्र तेजस्वी इति अभिमानी इति अर्थे प्रयुक्तः पुरुषः। परकृत निकृति, पर अन्यैः कृत निकृति, निकृति इत्युक्ते अत्र बैड थिंग, अपमानम् इति चिन्तयतु, एनिथिंग बैड, निकृति, सत्कृति न निकृति। कथं सहे इत्युक्ते सोढुं शक्नुवन्ति इति अर्थे भवति। अत्र पुस्तके अन्वयः अस्ति, अहम् एकवारं पठामि। इनकान्तः अचेतनः अपि सवितुः पादैः स्पृष्टः यत् प्रज्वलति तत् तेजस्वी पुरुषः परकृत निकृतिं कथं सहे। अत्र सुभाषितकारः किं वदति इत्युक्ते, इनकान्त मणिः अचेतनः, किन्तु सः अपि यदा सूर्यकिरणः तस्य उपरि किरणाः पतन्ति तदा सः किं करोति, सः ज्वलति, रियाक्षन्। अत्र ज्वलति केन कारणेन सः प्रयुक्तवान् इत्युक्ते, यदा सूर्यकिरणाः तस्य उपरि पतन्ति इनकान्त मणेः उपरि, तदा सः ज्वलति। अचेतनः मणिः अपि रियाक्षन् करोति। मनुष्यः, पुरुषः, सः तेजस्वी अस्ति, स्व अभिमानी अस्ति, स्वस्य एतस्मिन् विषये तस्य चिन्तनम् अस्ति, आदरः विषये, मान अपमान विषये तस्य चिन्तनम् अस्ति। तादृशः पुरुषः कथं सहे, किं कथं न सहे, अन्यैः कृत अपमानं कथं सहे, न सहते इति अत्र सुभाषितकारः वदति। अनन्तरं तात्पर्यं दत्तमस्ति, तद् अहं पठामि। लोके सामान्यः पुरुषः अपि अन्यैः कृतं स्वस्य अपमानं न सहते। स्वाभिमानी पुरुषः अन्यैः कृतम् अपमानं न सहते इति तु न वक्तव्यमेव। तस्य उदाहरणम्, अत्र एक दृष्टान्तं वदति कविः। तस्य उदाहरणमपि कविना दत्तं, यत् सूर्यकान्तमणिः यदा सूर्यकिरणैः स्पर्शं प्राप्नोति तदा झटिति प्रज्वलति, रियाक्षन् दर्शयति। अचेतने मणौ एव एतादृशः स्वभावः दृश्यते। किमुत सचेतनानां, पूर्वं वयं दृष्टवन्तः, किमुत कालिदासः प्रयुक्तं कृतवान् किल, तदा अचेतन वस्तु तादृशं रियाक्षन् करोति चेत् अभिमानी निश्चयेन करोति इत्यर्थे। किमुत सचेतनानां विषये तु वक्तव्यमेव नास्ति, निश्चयेन ते अपमानं न सोढुं शक्नुवन्ति इति सुभाषितकारः वदति। किन्तु कृष्णः तादृशं न वदति। मान अपमानयोः किमपि अस्माकम् उपरि स्पर्शनमेव न भवितव्यम् इति भगवद्गीतायां सः वदति। अतः ये सर्वं त्यजतु, मानम् अपमानं स्पर्शनम् उत्तमजनानां कृते किमपि तद् न करोति, ते जस्ट् वाक् थ्रू
इति कृष्णः वदति भगवद्गीतायां। किन्तु एषः सुभाषितकारः स्वस्य चिन्तनं सः वदति। अस्तु, अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् किमपि एकं पदम् अथवा अर्थ अवगमनं तत्र सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् सामान्य सुभाषितानि एव। वदतु भगिनि। என்ன ஜி கன்வே பண்றாங்க? சூரிய கிரகணம் படும்போது ஜொலிக்கிறதுன்னு அர்த்தமா? ஆமா, இப்போ ஒரு பிரிசம் இருக்கு. ஒரு பிரிசமோ ஜலம் இருந்தா ஜலம் இல்ல, இங்க மணி பிரிசம் தான். நீங்க பிரிசத்தை எடுக்கணும். மணினா என்ன மணி? அது என்ன சொல்றாங்க? அது அப்படி என்ன சொல்றாங்க? பிரிசத்துல அது மிளிர்றது, ஒளிர்றது, பிரதிபலிக்கிறதுன்னு சொல்றாங்க. அப்புறம் என்ன சொல்றாங்க அதுக்கு? இந்த மாதிரி இல்ல, இட் ரியாக்ட்ஸ் இல்லையா? இட் இஸ் ரியாக்டிங். சி when it is touched by the surya rays, it reacts. See, it makes into various colors and reflects. It does some reaction. Okay, அது மாதிரி when abhimana yuktah purushah tasya krite अन्ये कोऽपि अपमानं करोति चेत् सः reacts इति वदति. सः ओढुं न शक्नोति. He cannot tolerate that. So he is reacting. That is very normal इति वदति सः कविः. அது சகஜமா நடக்கிறது. இல்ல, இது நடக்கும்ங்கறாரு. ஈவன் அச்சேதனः வஸ்து when it is reacting, then what about the man who is an abhimani, who has this ego? He will react इति वदति. अतः यस्य कस्यापि निकृति न करणीयः, अपमानं न करणीयम् इति अत्र सूचना. If you insult anyone, it is quite natural. He will really retort. He will react. So don't try to belittle anyone. அடுத்தவங்களை எதுவும் தோண்டி கேவலமா பேசாத. And he gives a drishtantam. First pade purnate ka drishtantam. Just like this prism or surya kanti jewel money. Let us take it as a prism. See, if a light falls on the prism, it reflects with various colors and all those things. Sapta varnaha drishyante. What does it mean? It means it is reacting. It is a achetana vastu is reacting. If that is the case with achetana vastu, what about a chetana purusha? So if you do apamanam to him, he will certainly react. So what is the message? Don't belittle anyone. Yasya kasyapi apamanam na karotu iti eva artha atra tatparya arthah. इदानीं स्पष्टं वा? अग्रिमश्लोकं प्रति गच्छामः। अकृत्यं नैव कर्तव्यं प्राणत्यागेऽपि संस्थिते न च कृत्यं परित्याज्यम् एष धर्मः सनातनः। अकृत्यं न एव कर्तव्यं प्राणत्यागे अपि संस्थिते न च कृत्यं परित्याज्यम् एषः धर्मः सनातनः। सनातनधर्मः विषये वदति। अकृत्यं न एव कर्तव्यम्। अकृत्यम् इत्युक्ते बैड थिंग, अधर्मकार्यं न एव कर्तव्यं, कदापि न करणीयं। कदापि वैशिष्ट्यं वदति, प्राणत्यागे अपि संस्थिते। इदानीं यु आर फेसिंग डेथ, प्राणत्यागसमये मरणसमये अपि इदानीं मरणं संभवति इति स्थितिः, तथापि अधर्मकार्यं न करणीयम्। अनन्तरं कृत्यं न परित्याज्यं मरणसमयेऽपि। मरणसमयेऽपि कृत्यं धर्मकार्यं न परित्याज्यं न त्यक्तव्यम्। इदानीं मम मरणं सम्भवति इति कारणात् अधर्मकार्यं न करणीयम्।
मरणं सम्भवति इति स्थितिः अस्ति संस्थिते तस्मिन् स्थितौ अपि इदानीं मम मरणं भवति अतः अहं मम इच्छानुसारं किमपि एकम् अधर्मकार्यं करोमि या न अतः मरणं सम्भवति इति स्थितिः भवति चेत् तस्मिन् समये अपि यदि अधर्मकार्यं न करणीयम् अनन्तरम् इदानीं मरणं भवति अतः अहं एतत् त्यक्त्वा अन्ये किमपि करोमि तदपि न भवतु सर्वदा सुभाषितकारः वदति धर्मकार्यमेव करणीयम् एषः धर्मः सनातनधर्मः अतः तदेव सनातनधर्मः अस्मान् बोधयति इति अत्र सुभाषितकारः वदति सर्वदा धर्मम् अनुसृत्य कार्यं करोतु जीवनं करोतु अधर्मकार्ये कदापि प्रवृत्तः न भवतु इति अत्र सुभाषितकारः वदति अहं पुस्तके दत्तम् अन्वयं पठामि प्राणत्यागे संस्थिते अपि सन्दर्भे अपि सम्मुखीकृते अपि अकृत्यं न कर्तव्यमेव कृत्यं च परित्याज्यं न एषः सनातनधर्मः तात्पर्यं सामान्यतः लोके जनाः आपत्काले यत् किमपि अकार्यं कर्तुं सिद्धाः भवन्ति किन्तु अस्माकं संस्कृतिः अस्मान् उपदिशति यत् यस्यां कस्याञ्चिदपि परिस्थितौ मनुष्येन अकार्यं न करणीयम् प्राणत्याग प्रसंगे प्राप्ते सत्यपि अकार्यस्य चिन्तनं न युक्तम् इति यथा अकार्यस्य करणं न युक्तं तथैव स्वस्य धर्मस्य परित्यागः अपि न युक्तः धर्मस्य पालनं सर्वदा करणीयं धर्मपालनात् च्युतः न भवामः सन्दर्भः किमपि भवतु सर्वदा अहं धर्मकार्ये प्रवृत्तः भवामि अधर्मकार्ये प्रवृत्तः न भवामि इति अस्मान् सनातनधर्मः बोधयति इति सुभाषितकारः वदति अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु अत्र किमपि एक पदं कर्तव्यम् इत्युक्ते तत् धर्म इति अर्थे ड्यूटी अकर्तव्यं न कर्तव्यम् अकर्तव्यं वाट् इस् नाट् टु बि डन् प्राणत्यागे संस्थिते इन् दि at that juncture संस्थिते अपि परित्याज्यं परित्यजतु इति भावः न भवतु एव सनातनधर्मः निरन्तरधर्मः अस्माकं धर्मः हिन्दुधर्मः सनातनधर्मः अतएव सनातनधर्मः इति वदामः अस्तु अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु नो चेत् वयं शान्तिमन्त्रेण समापयामः शान्तिमन्त्रं वदति वा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः गुरुभ्यो नमः हरिः ॐ